अक्षपञ्चकं गिरान्तेर्तानुसन्धातृश्चिरान्ते वासिनो हरे पुरान्ते दर्शनोत्कान्नः स्मरान्ते स्वीयमुन्नयन् घोषायाषाढाब्दनादवेशशेषादिकेकिनां द्वेषान्तासुरपाषाणपेशायाश निरोषधूः भाषाशेषाङ्गभूषणां घोषाभाषोषधा एषा तवैषा निर्दोषा तोषाय स्वाद्ययास्य मे यद्यविद्याब्धिशब्दाभा मार्गे कलकलप्रभ स्वर्गिणामुपदेशे सा बल्गवाद्यस्वनायते सेनाया वैरिसेनाया नाकीनां स्वापि नाकिनां भयाभयप्रद स्यान्नो भयायां होभयाया सा भीरुणा वैरिणः पापाद्यारुणा दक्षपञ्चकात् यतिनावादिराजेन कृतिनेयं कृतिः कृता इति श्रीमद् आदिराजपूज्यचरणविरचितम् अक्षपञ्चकं सम्पूर्णम्। भारती रमणमुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु।